ॐ श्री गुरुभ्यो नमः। ॐ श्री सद्गुरुभ्यो नमः। ॐ श्री परमेष्ठे गुरुभ्यो नमः। शरीरं स्वरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बान्धवः सर्वमेतद्विजातम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिकृत्यं सुपत्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं श्ममामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्द मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं यशो मे गतं दिक्षु दानप्रतापात् जगद्वस्तु सर्वं करे सत्प्रसादात् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं न भोगे न योगे न वा वाजिराजो न कान्ता सुखे नैव वित्ते सुचित्ता मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं अरण्येन वा स्वस्य गेहेन कार्येन देहे मनो वर्तते मे त्वनर्घे मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं अनर्घ्याणि रत्नानि मुक्तानि सम्यक् समालिङ्गिता कामिनी यामिनीषु मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं गुरोरष्टकं य पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेत् वाञ्छितार्था पदं ब्रह्मसंज्ञा गुरोरुक्तवाक्ये मनो य
यस्य लग्नः ॐ श्री गुरुभ्यो नमः ॐ श्री सद्गुरुभ्यो नमः ॐ श्री परमेष्ठे गुरुभ्यो नमः।